11 मुखी हनुमान जी का यह ज्वालामुखी दुष्ट दमन उग्र उल्टारी तांत्रिक मंत्र बजाकर एक बार भी सुन लिया तो भूत प्रेत और आपका सभी शत्रु उल्टा होकर जीवन भर सुलगता रहेगा। वैसे भी इन दुष्ट विचार वाले व्यक्तियों पर गौर किया जाए तो ये व्यक्ति हमेशा किसी ऐसे व्यक्ति को देखकर सुलगते रहते हैं जो व्यक्ति किसी से विवाद करना पसंद नहीं करता है, सही कर्म करते हुए अपनी मेहनत से 2 पैसे कमाता है और तरक्कियों की सीढ़ियां चढ़ते जाता है। लेकिन ये दुष्ट विचार वाले शत्रु हमेशा उन्हें तरक्की वाली सीढ़ियों से गिराना चाहता है, झूठे आरोप लगाता है और हमेशा बर्बाद करने और प्राण लेने की इच्छा रखता है। अगर इनकी ये सब षड्यंत्र सफल नहीं होता है तो ये दुष्ट प्राणी तंत्र और भूत प्रेत जैसी नकारात्मक शक्तियों के माध्यम से हानि पहुंचाना चाहता है। आज मैं इन्हीं दुष्ट शत्रुओं को भस्म करने वाले 11 मुखी हनुमान जी का दुष्ट दमन उग्र उल्टारी तांत्रिक मंत्र का उच्चारण पाठ करने जा रहा हूं भक्तों, जिसको श्रवण कर आप भी हमेशा सभी प्रकार के शत्रु बाधा से मुक्त रह सकते हैं और आपका शत्रु अपने ही ईर्ष्या, द्वेष और जलन की भावनाओं में उल्टा होकर सुलगते हुए कर्म फल भोगता रहेगा। बस आप निर्भय होकर 11 मुखी हनुमान जी का ध्यान करते हुए इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने। हनुमान जी आपके ऊपर से शत्रु बाधा खत्म करके आपकी सभी मनोकामनाओं की पूर्ति अभी से करना प्रारंभ कर देंगे भक्तों, क्योंकि ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी ज्वालामुखी उग्र उल्टारी तांत्रिक मंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय, तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय, तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय, तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय, तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय, तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय, तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते, ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड, रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी, काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे, दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए, शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुं एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। नील ज्वाला उद्गम प्रचंड, उल्टा शत्रु जले अखंड। रुद्र बपु महाक्रोध भारी, रिपु सुलगे क्षण में सारी। काल प्रलय कर त्वरित गर्जे, शत्रु दलन कर तुरत भस्मे। दुष्ट चक्र विनष्ट हो जाए, तांत्रिक जाल स्वयं जल जाए। शब्द साचा पिंड काचा, फुरो मंत्र ईश्वरो वाचा। ओम ह्रीं क्लीं हुम एकादश वक्त्राय हनुमते ज्वालामुखाय सर्वशत्रु मर्दनाय तंत्र विघ्न विनाशकाय स्वाहा। जीवन भर सभी प्रकार के शत्रु बाधा से मुक्त रहने के लिए आप सही कर्म करते रहें और 108 दिन तक नित्य दिन जब भी आपको समय मिले इस मंत्र पाठ को बजाकर पूरा श्रवण करें। मंत्र को लाइक और वीडियो को शेयर करें, चैनल को सब्सक्राइब करें और इस दरबार की घंटी को एक बार जरूर बजाएं। धैर्य के साथ हनुमान जी पर विश्वास रखें, हनुमान जी आपको हमेशा खुशहाल और सुरक्षित रखेंगे। भक्तों।